ಅಂದರೆ ಉಭಯತ್ರಾಪಿ ಅಗ್ನಿರ್ವರ್ತದೆ ಅಗ್ನೇಯ ಹೋತ್ರ ಮಾತ್ರ ಇದೆ ಲಕ್ಷಣಯ ಅಗ್ನೇಯ ಹೋತ್ರಮಿದೆ ಏಕದೇಶ ಉರ್ಚ ಸ್ವೀಕೃತ ಕದಾ ಯತ್ರ ಅನುಷ್ಠೀಯತೆ ತತ್ರ ತ್ಯಾಗ ಕೀದೃಶೋ ಭವತಿ ಇತಿ ಸ್ವೀಕಾರ್ಯಂ तथा सति वस्तुतः वक्तव्ये अग्नये ज्योतिषे सूर्याजदन्नोम सूर्याय ज्योतिषे अग्नयदन्नोम इत्येव वक्तव्यम् आपतति प्राधान्यं प्राधान्येन विवक्षितम् इति उच्यते वा तत्रापि सा देवता वर्तते न वा इत्येतावन्मात्रं तैरुक्तम् अग्निः देवता अग्नये होत्रं होमः अस्मिन् कर्मणि वर्तते न वा प्राधान्यन आवश्यकता कीदृशी तत्र किं भवति अर्थं सत्येन परिशिञ्चामि इत्यायाति सत्यम् उभयत्रापि उभयमपि वर्तते यद्यपि एकस्य करण तत्र एकस्य आचार्याः एकस्य करणत्वम् एकस्य कर्मोद्देश्यत्वं तत्र उद्देश्यस्य प्राधान्यमिति ज्ञायते अत्र तु नहि अत्र अग्नेः सूर्यस्य च देवतात्वं स्वीक्रियते वा सायं होमे कैश्चन स्वीक्रियते इति आधुनिककाले न केनापि क्रियते कैश्चन सपक्ष स्वीक्रियते तर्हि त्यागोपि तथैव वक्तव्यः प्रातः इति तदेव मया उक्तं सत्यम् अर्थं त्वा सत्येन इत्यादौ एकस्य करणत्वम् एकस्य उद्देश्यत्वं वर्तते इति उद्देश्यस्य प्राधान्यं स्वीक्रियते अत्र तावत् सर्वम् एकेनैव एक एव विभक्त्या प्रतिपादितमिति कृत्वा सर्वस्यापि प्राधान्यमेव भवतु यथा परन्तु यस्मिन् पक्षे उभयदेवतालिङ्गं नास्ति तस्मिन्नपि पक्षे अग्निहोत्रमित्यस्यैव नाम दृश्यते तर्हि कथमित्युक्ते अग्निहोत्राक्षे कर्मणि अग्निः देवता वर्तते वा न वा एकत्र वर्तते अन्यत्र नास्ति इति अभ्यासे नास्ति बहुत नाम इति धिया अतः तत्र किमित्युक्ते लक्षणा नास्ति तत्र लक्षणा इति न केना सायं प्रातरभ्यासयोः अग्निः देवता अस्ति तस्मात् अग्नये होत्रम् अस्मिन् इत्युक्ते सायं प्रातरभ्यासविशिष्टकर्मणि इति उक्त्वा तत्र प्रवृत्तिनिमित्तम् उपपादयितुं शक्यते विनयलक्षणम् इति उक्तम् अतः अत्र तु लक्षणा स्वीकर्तव्या एव भविष्यति यागे लक्षणा स्वीकर्तव्या एव भविष्यति इति कारणेन यागनामत्वं न युक्तम् इति पूर्वपक्षे एकपक्षः प्रसङ्गेन इदमपि उच्यते औपासनहोमविषयेपि स्थालीपाकवद्दैवतम् इति निर्दिष्टम् एवञ्च अग्नयस्वाहा अग्नयशिष्टकृते स्वाहा इत्येवं प्राप्यते तथा सति सौरीपूर्वाहुतिः प्रातरित्येके इति द्वितीयं सूत्रं वर्तते तेन अस्माभिः सूर्यायस्वः अग्नयशिष्टकृते स्वः अग्नयस्वः अग्नयशिष्टकृते स्वः इत्येव हूयते अत्र तत्र प्रतिपादितदिशैव अत्रापि एकमेव उपासनम् अस्माकमपि अत्र आगतं किल एतदनुसृत्या इति प्रतिपादनं प्रसङ्गादित्युक्तं मया अत एव अत्र सप्तसु यागेषु विश्वेदेवाः विधीयन्ते इत्युक्तं कथं विधीयन्ते इत्युक्ते तत्र यथा तप्ते पैसितध्यान इति सा वैश्वदेव्यामिक्षा वाजिभ्यो वाचनम् इत्यत्र पूर्वपक्षे वाजिभ्यो वाचनम् इत्यस्मिन् वाक्ये समुच्चयेन वाचनरूपद्रव्यमपि पूर्वयागे एव विधीयते इति उक्तं तद्वदत्र न यतः तत्र तु किमस्ति वाजिभ्यः इत्यस्य एवं व्युत्पत्तिस्वीकृता वाजम् अन्नम् आमिक्षारूपं येषां
ते वाजिनः इत्युक्ते विश्वेदेवाः तेभ्यः वाजिनद्रव्यम् इत्युक्ते तादृश वाजिनद्रव्यविशिष्टेभ्यः विश्वेभ्यो देवेभ्यः आमिक्षाद्रव्यविशिष्टेभ्यः विश्वेभ्यो देवेभ्यः वाजिनद्रव्यम् अपि देयम् इति तत्र लभ्यते. अत्र तु तथा नास्ति इत्युक्ते किञ्चित् भेदः. तत्र पूर्वद्रव्यविशिष्टदेवताभ्यः अन्यद्रव्यं विधीयते इति पूर्वपक्षः. अत्र पूर्व कृत्यानक्षत्रमित्यादौ विश्वे देवा देवताः देवतात्वं व्यासज्जवृत्तित्वेन वर्तते इति बहुत्वस्थले वा द्वित्वस्थले वा देवता देवतात्वम् एकम् इति चेत् देवता इत्येव वक्तव्यम्. अत्र च पूर्वप्रकृतानि यानि द्रव्याणि तेषु द्रव्येषु विश्वेदेवाः विधीयन्ते. देवतान्तरं तत्तद्वाक्ये अग्न्यादिदेवतान्तरं प्राप्तम्, अत्र विश्वेदेवाः विधीयन्ते. तथा च विकल्पेन अत्र विश्वेषां देवानां निवेशः इति. यतः वैश्वदेवेन पूर्वद्रव्येषु विकल्पेन विश्वेषां देवानां निवेशः प्राप्ता तदेव समाधीयते. भोः इदानीं तदेव उपपाद्यते, प्रथमतः वक्तव्यं किल. सत्यन्यायः अग्रे आगमिष्यति, सः न्यायः सिद्धान्ते इति न, द्वितीयाध्याये आगमिष्यति न उत्पत्तिशिष्टं प्रकृते. इदानीम् अगत्या इति एकं पदमस्ति तत्र. अगत्या इत्युक्ते कः अभिप्रायः? नामत्वे वैयर्थ्यं, नामत्वे वैयर्थ्यम् इति पूर्वपक्षिणा स्वीकृतं. तर्हि किमपि कर्तव्यं खलु, गुणः विधातव्यः, अतः गुणः विधीयते. उत्पत्तिशिष्टगुणबलीयस्त्वं भवन्तः चिन्तयन्ति चेत् वाक्यं व्यर्थं भवति. तस्मादेव उक्तम् अगत्या सप्तसु यागेषु विश्वेदेवानां विश्वेषां देवानां विधानम् इति. तत्र च कः प्रकारः इत्युक्ते समुच्चयेन वा विकल्पेन वा इति विचारे मया इदमुक्तं. तत्र उपपादितं विकल्पेनैव विश्वेदेवाः विधीयन्ते. कुतः इत्युक्ते तत्र यथा पूर्वद्रव्यविशिष्टदेवतासु गुणविधिः इति तद्वदत्र नास्ति, केवलं पूर्वप्रकृतद्रव्येषु विश्वेदेवाः विधीयन्ते. तस्मात् देवताविशिष्टद्रव्येषु इति नास्ति इति कारणेन अत्र विश्वेषां देवानां केवलं विधानम् इति कारणेन विकल्पेन विधानं भवितुमर्हति. अतः अत्र विकल्पः इति. इदानीम् अस्तु अत्र गुणविधानं, तथापि उत्पत्तिशिष्टगुणबलीयस्त्वं स्वीकुर्मश्चेत् अत्र पूर्वप्रकृते गुणविधानं न सम्भवति खलु. तस्मादत्र नामधेयत्वमेव स्वीकर्तव्यम् इति चेत् पुनः पूर्वपक्षी वदति, उत्पत्तिशिष्टगुणबलीयस्त्वं स्वीक्रियते चेदपि वाजिनन्यायेन कर्मान्तरत्वमेव भविष्यति इति. अतः अत्र द्रव्यदेवताविशिष्टकर्मान्तरविधानमस्तु इति द्वितीयः पूर्वपक्षः. तत्र त्रिंशदाहुतयो हूयन्ते इति लिङ्गम् अनुपपन्नं भवति इति चेत् तत्र उच्यते तत्र नवप्रयाजा इत्यन्ते न वा नु याजाः अष्टो विंशति द्वा वा घारो द्वा वाद्यभावो त्रिंशत् सम्पद्यन्ते इत्यत्र केवलम् अन्तिमं वाक्यं मनसि कृत्य आदौ विचारः क्रियते. त्रिंशदाहुतयो हूयन्ते इति इदं लिङ्गम् अनुपपन्नं भवति, एक आहुतिः अधिका भवति खलु इति. तत्र समाधानं वदति, यथा चतुर्दशपौर्णमास्याम् आहुतयो हूयन्ते त्रयोदशामावास्यायाम् इत्यत्र सान्नाय्य यागयोः सन्नि तत्र सम्प्रतिपन्नदेवतागत्वात् तत्र आहुतेः एकत्वं गणितं, तद्वदत्रापि आमिक्षायागस्य एतस्य कर्मान्तरस्य च सम्प्रतिपन्नदेवतागत्वात् युगपदेव आहुतिः इति कारणेन तत्र एकत्वेन आहुतेः गणना कृता इति कृत्वा त्रिंशदाहुतयो हूयन्ते इति लिङ्गम् उपपादयितुं शक्यते इति. तथापि अष्टौ हविंषि इति तु अनुपपन्नमेव भवति, यतः हविषां प्रधानहविषां नवत्वं सम्पद्यते. तस्मात् अष्टौ हविंषि इति लिङ्गस्य अनुपपत्तेः अयमपि पक्षः समीचीनः नास्ति इति. तर्हि तृतीयपक्षः उच्यते, वैश्वदेवीमामिक्षामित्यत्र एतद्वाक्यविहितयागोद्देशेन आमिक्षाद्रव्यविधानमस्तु.
वैश्वदेवेन यजेत इत्यस्मिन्नेव वाक्ये देवता विशिष्ट यागविधानमस्तु इति। तथा च अष्टो एव हविंषि भवन्ति तस्मात् तस्य लिङ्गस्यापि अनुपपत्तिः नास्ति इति। इदानीं सिद्धान्तः उच्यते, कर्मभेदकप्रमाणस्य नामधेयत्वेन उपपत्तौ अतिरिक्तविध्यापादकस्य कर्मान्तरविधानस्य स्वीकरणम् अनुपपन्न अनुचितम् इति। तस्मात् अत्र नामधेयत्वमेव स्वीकर्तव्यम् इति। यतः द्वितीयपक्षे कर्मान्तरत्वं स्वीकृतं, प्रथमपक्षस्तु अत्यन्तं दुर्बलः, स तु द्वितीयपक्षोपपादनेनैव निरस्तः। द्वितीयपक्षे कर्मान्तरत्वं भवति, कर्मान्तरत्वे विधिगौरवं भवति, तदपेक्षया नामधेयत्वेन उपपत्तिसम्भवे नामधेयत्वस्वीकरणमेव उचितम् इति। अत एव अस्मादेव कारणात् तृतीयोऽपि पक्षः न समीचीनः इत्युक्ते, वैश्वदेवेन यजेत इत्यत्र यागविधानं स्वीकृत्य तत्र आमिक्षावाक्ये द्रव्यमात्रविधानम् इति पक्षः अपि न समीचीनः, यतः अत्रापि विधिद्वयम् आपद्यते एव। परन्तु विधिद्वयम् आपद्यते चेदपि लाघवमेव भवति। कथमित्युक्ते गुणविधिः एकः, यदि द्रव्यदेवतोभयविशिष्टकर्मविधानं कर्तव्यं, गौरवं भवति, आर्थिकविशेषणविधिकल्पनं तु कर्तव्यमेव अन्ततः। श्रुतविधिरेव लब्धश्चेत् किमर्थम् आर्थिकविशेषणविधिकल्पनं कर्तव्यं? तस्मात् अस्मिन् पक्षे विधिगौरवम् इति वक्तुं न शक्यते इति यदि अस्वारस्यं मन्यते तर्हि तत्र प्रायपाठान् अनुपपत्तेः इदं वाक्यं वैश्वदेवेन यजेत इति इदं वाक्यं यागविधायकं न इति उच्यते। कथमित्युक्ते आग्नेयमष्टाकपालनिर्वपति इत्यत्र निर्वपतिपदं यागविधायकम् इति स्वीकृतं, द्रव्यदेवताविशिष्टयागविधायकं। तदेव पदम् अग्रिमवाक्येष्वपि अनुवर्तते, अनुषज्यते। आग्नेयमष्टाकपालनिर्वपति सौम्यं चरुम् इत्यादमपि निर्वपति निर्वपति इत्येव अनुवर्तते। तथा च वैश्वदेवीमामिक्षा पूर्णं पक्ष्यते चेत् अन्यैरपि ज्ञातुं पार्यते, अमीमां पूर्णं पक्ष्यते चेत् अमीमांसकैरपि ज्ञातुं शक्यते, नास्ति नास्ति इत्युक्ते भवतु। तत्र आमिक्षावाक्ये आमिक्षावाक्यात् पूर्वम् आमिक्षावाक्यात् परञ्च एतदेव निर्वपति इति अन्वीयमानं सत् आमिक्षावाक्ये अनन्वये कोऽपि हेतुः न दृश्यते इति कृत्वा तत्रैव यागविधानं स्वीकृतं। वैश्वदेवीमामिक्षाम् इत्यत्रापि अनुषक्तस्य निर्वपति इति पदस्य पूर्ववाक्येष्विव यागविधायकत्वमेव लक्षणया यागविधायकत्वमेव उचितं। तस्मात् वैश्वदेवीमामिक्षाम् इत्यत्रैव यागविधानम् इति सिद्धम्। एवं सति वैश्वदेवेन यजेत इत्यत्र यागविधानं तादृशयागोद्देशेन आमिक्षावाक्ये द्रव्यविधानम् इति पक्षः न समीचीनः इति। इदानीं नामधेयत्वपक्षे प्रयोजनं नास्ति, तत्र एवं भवति, एवमस्ति देवताविधानं, तत्र निर्वपतिपदं द्रव्यदेवतोभयविशिष्टयागविधायकत्वेन अन्येषु वाक्येषु दृष्टं चेत् अत्रापि तथैव स्वीकर्तुम् उचितम्। तत्र द्रव्यमपि लब्धम् आमिक्षारूपं द्रव्यं लब्धमस्ति, तावत् स्वारस्यं यावद् अस्मिन् पक्षे अस्ति तावदस्ति वा? वाक्यवैयथ्यं नाङ्गीक्रियते किल, अत्र वाक्यस्य अन्यत् प्रयोजनमुच्यते चेत् इदानीं नामधेयत्वस्य अन्यत् प्रयोजनमुच्यते। इत्येव दृष्ट्या तैः स पक्षः प्रतिपादितः, इदानीं पूर्वपक्षे प्रयोजनान्तरं नास्ति इति इदानीं सिद्धान्ति प्रयोजनान्तरं प्रतिपादयति। अयमपि दोषः किञ्चिदस्ति, किञ्चित् प्रायपाठभङ्गोपि वर्तते। हा प्रायपाठभङ्गः, हा तत्रापि स भङ्गः सामान्यो नास्ति, यतोहि एतावत्पर्यन्तमेव निर्वपति इति अनुवर्ततां इत्युक्ते शृण्वन्तु वैश्वदेवीमामिक्षामित्यस्य वैश्वदेवेन यजेता इत्यत्र सम्बन्धकल्पनाय
एतावत्पर्यन्तमेव निरुपदी चस्तु इति यदि उच्येत तर्हि तदनन्तरं वर्तमान जावापृथिवीजमेकपालम् इत्यस्य विधायकत्वमेव न स्यात्। कथं केन वाक्येन अत्र स्थित यजेन इति वाक्ये यागः विधीयेत वा? अपि च अन्यद् एकं वदामि, एकं निर्वपति इति पदस्य कथञ्चित् स्वारस्यम् उपवादयितुं शक्यते, परन्तु इमानि अष्टौ वाक्यानि खलु, अष्टसु एकं वाक्यं केवलं द्रव्यविशिष्टयागविधायकम्, अन्यानि वाक्यानि द्रव्यदेवताविशिष्टयागविधायकानि इत्युक्ते तस्य सार्थक्यम् अन्येन प्रकारेण उपपाद्यते इति सिद्धान्तः। प्रयोजनं तु सिद्धान्ते, अन्यदुच्यते किल, तत्र प्राचीनप्रवणवैश्वदेवेन यजेत, एवं वसन्ते वैश्वदेवेन यजेत इति, तत्र वसन्तकालसम्बन्धद्वारा चातुर्मास्य संज्ञकत्वलाभद्वारा प्राधान्यसिद्धिः, फलसम्बन्धद्वारा प्राधान्यसिद्धिरेव प्रयोजनम् इति आदौ एव सङ्गतिकथनवेलायामेव तदुक्तं। परन्तु अत्र प्रवृत्तिनिमित्तं किम् इत्युक्ते, यद्विश्वे देवास्तमयजन्ता तद्वैश्वदेवस्य वैश्वदेवत्वम् इति अर्थवादश्रवणात् साक्षात् विश्वदेवकर्तृकत्वं श्रवणात् साक्षात् श्रुतावेव श्रवणात् विश्वदेवकर्तृकत्वं प्रवृत्तिनिमित्तम् इति उक्तं। परन्तु एतत् खण्डदेवाचार्यैः न स्वीक्रियते, अर्थवादे यदुक्तं तत् स्वार्थे प्रमाणं न भवति इति कारणेन, अर्थवादः स्वार्थे प्रमाणं न भवति इत्यतः अस्ति वास्तविकत्वं न वास्तविकत्वम् इति उभयं न निर्धार्यते, अतः तादृशस्य यस्य वास्तविकत्वं न निर्धारितं तादृशस्य अर्थस्य प्रवृत्तिनिमित्तत्वं वक्तुं न युक्तम् इति कारणेन विश्वदेवदेवतायागसमुदायाश्रयत्वं प्रवृत्तिनिमित्तं क्षत्रिन्याय तत्र आचार्यः अर्थवादानां स्वार्थे तात्पर्यं सर्वात्मना नास्ति इति केषाञ्चन मीमांसकानां बहुत्र तेजस् आज्यस्यैव ग्रहणमिति कथं राशस्य प्रतिपादनान्यथानुपपत्य तत् स्वीक्रियते, यद्विधेयं तत् सूच्यमिति न्यायः तत्रैव आगतः। परन्तु अर्थवादः सर्वोऽपि किञ्चित् अर्थं वेदान्तिनां मतं न, मीमांसकानां विधमेव तदेव मया उच्यते। मीमांसकानां तावत् वार्तिककाराणां सर्वात्मना अर्थवादानां स्वार्थे तात्पर्यम् अत्यजत प्राशस्त्यं स्वीक्रियते इति कण्ठरवेण प्रोक्तं भवतु व्याकरणाधिकरण उपान्ते। अतः अर्थवादानां सत्यत्वं न स्वीकरणीयमिति यत् भाष्यमतं वर्तते तदनुसारिणां तावत् एतैः उक्तरीत्या स्वीकरणीयम्। एतेपि तदुक्तरीत्या स्वीकृता एव भाट्टदीपिकाकाराः, यतः शब्दमात्रस्य देवतापरत्वं प्रतिपाद्य देवतात्वं प्रतिपाद्य पुनः उत्तरवाक्ये एव एवं ब्रवतोपि मे वाणी दृश्यति इति हरिस्मरणमेव शरणमिति वदन्तः, तेषां तावत् निरीश्वर अदे विग्रहादिपञ्चकनिरासे एव तात्पर्यं दृश्यते, परन्तु तत् प्रमाणं भवति वा न वा? प्रामाण्यम् इत्ययं विषयः अनन्तरं वक्तव्यः, इदानीं तावत् विषयः किमिति वाक्यशेषत्वेपि इदानीं विचारस्य कालो नास्ति आचार्याः, विचारस्य कालो नास्ति, यदि कालः अवश्यं दीयते होरात्मकः तत् सम्यगेव निरूपयामः, यत् अर्थवादानां सत्यत्वस्वीकार अभावे बहवो दोषाः समागमिष्यन्ति, केवलं वाग्वृत्ति न सन्ति तेषां सर्वेषां चित्राधिकरणेपि एकं वदामि, अर्थवादशब्देन विरोधे गुणवादस्यादनुवादो निर्धारिते इति द्वयं परित्यज्य भूतार्थवादस्तद्धानादित्यत्र प्रामाण्यम्, तत्र अर्थवादत्वावच्छेदेन न
यत्र तावत् प्रमाणान्तरेण संवादो वा विरोधो वा नास्ति तादृशस्य अपूर्वत्वात् इति अर्थवाद त्रैविध्यम निधान सिद्धे जापते रात्मनो भपामुदखिदतु इति चेत् सर्वं सत्यमेव अर्थान्तरं स्वीकृत्य यागः शीघ्रफलप्रदः उत्तरक्षणे एव तूपनं पशुम् उत्पादितवान् इत्येवं सर्वदा तत्र विचार्य शब्दस्य अर्थान्तरं स्वीक्रियते अर्थवादसत्यताम् अपरित्यज्यैव इति तैः उक्तं तत्र भवतु सान्योविषयः स्वीक्रियतां प्रावहानिः तेन तेषां मतं बहु दृढं वर्तते स्वारस्यं नास्ति इति न सत्यत्वं नास्ति इति प्राम विधिर्नेतुं कथं वा न शक्यते यद्विधेयं तत् स्तुत्यमिति खलु अर्थवादेन यत् स्तूयते तस्य विधिः उन्ने श्रुतेः श्रुतिरङ्गवाक्यप्रकरणा इत्यादौ श्रुतेः कल्पनीयत्वं वर्तते किल कल्प्यत्वं किञ्चित् दृश्यतां किञ्चित् सः किञ्चित् अर्थवादाः बहुविधाः भवितुमर्हन्ति वाक्यान्तरप्राप्तस्य पुनः अनुवादः भवति चेदपि सः अर्थवादः इति भवति प्रमाणान्तरप्राप्तः कदाचित् वेदप्राप्तस्य पुनः अनुवादः भवति चेदपि अर्थवादः इत्येव गण्यते सः विधिः इति वक्तुं न शक्यते तादृशस्थले किं भवति क्वचित् हि शब्देन तादृश अनुवादत्वं प्रतीयते तर्हि तादृशस्थले सः अनुवादः भवति अनुवादरूपः अर्थवादः अस्ति चेत् अनुवादस्य पूर्ववादान्यथानुपपत्य पूर्ववादं विना अनुपपत्तेः विधिः कल्पयितुं शक्यते न अत्र तु विधिकल्पनां विनापि इदं अयं वाक्यार्थः अन्यथा उपपादयितुं शक्यते केवलं प्रशंसापरतया दक्षिणं पूर्वं वैश्वदेवत्वम् इत्यत्र विश्वदेवकर्तृकत्वं विनापि एतस्य पर्वणः स्तुत्यर्थं विश्वदेवकर्तृकत्वम् उक्तम् इति स्वीकृत्यापि नयनं कर्तुं शक्यते इत्येव कुतः त्यक्तव्यम् इत्युक्ते वाक्यस्य अर्थत्वे तात्पर्यं न सम्भवति प्रशंसायां तात्पर्यं न सा श्रूयमाणः अर्थः किमर्थम् उपादीयते इति द्रष्टव्यं लक्ष्यार्थबोधार्थं श्रूयमा अय्योहो एवं विचार्यमाणे बहुधा विचारः प्रवर्तते क्षणं शृणोतु अत्र वाक्यस्य यद्विश्वे देवा समजजन्ता तद्वैश्वदेवस्य वैश्वदेवत्वम् इति निरुक्तरूपेण अर्थनिर्वचनं कृतं तर्हि तत् परित्यक्तुं कोऽपि अवसरो नास्ति उच्यते अर्थवाद इत्येतावन्मात्रेण तेन कृतं वा न कृतं वा अस्माभिः किं ज्ञायते इत्येवं स्वीकृतं प्रजापतिरात्मनो उपामुदखदतु इत्यत्रापि तत् तद्रूपमेव परन्तु तस्य सत्यत्वं वार्तिककारैरेव अङ्गीकृतं तत्र हेतुः स्पष्टतया प्रतिपादितश्च स एकः पन्थाः अयमेकः